आहो अद्य वास्तविकं प्रधानमंत्री नरेंद्र मोदी महोदयेन उक्तं स्वच्छता विषये तस्य विशेषाग्रहः तस्य स्वस्य राज्ये एव गुजरात राज्ये तस्य वयं स्वयं अनुभूतवन्तः पश्यन्तः स्मः वास्तविकं बहु स्वच्छता विषये तस्य आग्रहः अत्र दृश्यते कथं अस्मिन् स्वामीनारायण मन्दिरे तस्य परिसरे एतावत् स्वच्छता प्रचलति धूलस्य एकमपि कणं नास्ति सर्वत्र स्वच्छता एव स्वच्छता एवं बिना कटेः बिना दरीः उपवेष्टुं शक्यते बालाः अपि बहु सुन्दरं भ्रमणं कुर्वन्तः सन्ति मुखे हसन्तः अपि सन्ति बहु प्रसन्नाः सन्ति आनन्दमनुभवन्तः सन्ति सर्वत्र वयं पश्यामः पश्यतु एकमपि धूलकणं नास्ति एते कीदृशं स्वच्छतां कुर्वन्तः सन्ति विशिष्टयानद्वारा पश्यतु विशिष्टस्वच्छताभियानं चालकः अपि बहु प्रसन्नः विशिष्टस्वच्छता तेन सार्धं ज्येष्ठापि एतावत् वा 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 वास्तविकं विशिष्टस्वच्छता एतद् दृश्यते सम्पूर्णगुजरातराज्ये गुजरातराज्यस्य एतद् मुख्यैकं नगरं वडोदरानगरं तस्य स्वामीनारायणमन्दिरं संस्कृतभारत्याः अखिलभारतीसमीक्षायोजनागोष्ठ्याम् एषः परिस्थितिः दृष्टः स्वच्छतायाः विशेष अनुभवः अत्र चेन्नैतः श्रीरामः विद्यमानः स्वच्छतां दृष्ट्वा बहु प्रसन्नः अभूत् पश्यतु कियत् प्रसन्नता स्वच्छतायै वाह् वाह्